नमो नमः। अस्याम् ईपीजी पाठशालायां भवतां समेषां हार्दं स्वागतम्। अहं बिहारीलाल शर्मा, दिल्लीस्थ श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य ज्योतिषविभागे आचार्यः। अद्य वयं ज्योतिषशास्त्रस्योद्भवः विकासश्च इति विषयम् अधिकृत्य वैदिकसाहित्ये ज्योतिषशास्त्रस्योद्भवो इत्यस्मिन् विषये पठिष्यामः। अद्यतनस्य विषयस्य त्रीणि पाठ्यांशतत्त्वानि वर्तन्ते। तत्र हि ज्योतिषशास्त्रस्य परिचयः, ज्योतिषस्य व्युत्पत्त्यर्थाः, वैदिकसंहितासु ज्योतिषविषयकतत्त्वानां विवेचनं च। मानवः स्वभावतः अन्वेषकः प्राणी। स निसर्गतः स्वकल्याणं वाञ्छति। समङ्गलं सुखानि च आकाङ्क्षते, अमङ्गलं दुःखानि च वारयितुं प्रयतते। स समीहते यतस्य सर्वाण्यपि कार्याणि शुभवेलायां माङ्गलिकवेलायां वा प्रारब्धानि स्युः, येन स मनोऽभिलषितं फलं प्राप्तुं समर्थो भवेत्। एतदर्थं ज्योतिषं विना किमपि शास्त्रं साहाय्यं न करोति। आपदः जातकं पीडयितुं समर्था न भवेयुः। दुःखप्रदाः घटनाः, भयावह स्थितयो, मनोकामना विध्वंसका घटिकाश्च तं न निपातयेयुः। अतः स तद्विषये संपूर्णतया ज्ञानं प्राप्तुमिच्छति, येन तदागमनात् प्रागेव सावधानो भूत्वा तन्निवारणे सामर्थ्यं संगृह्णीयात्। संपूर्णस्य भाविकालस्य ज्ञाने अस्य उत्कण्ठा स्वभावत एव जायते। वेदपुरुषस्य चक्षुर्भूतं ज्योतिषशास्त्रं मानवस्य इताम् इच्छां सर्वतो भावेन पूरयति। अनेन मानवस्य भाविकालज्ञानं सम्यक्तया क्रियते। काले कस्मिन् का घटना घटमाना भविष्यति, काः विपत्तयः आगमिष्यन्ति, कस्मिन् काले भाग्योदयो भविष्यति, कस्यां स्थितौ शत्रवो रोगाश्च तं पीडयिष्यन्ति, कदा वर्षा भविष्यति, कदा शैत्यं प्रवर्तिष्यति, कदा भीषणं परिवर्तनं सञ्जायमानं भविष्यति, कदाच युद्धादिकस्य स्थितिः प्रादुर्भविष्यति इत्यादिकं सर्वमपि ज्योतिषशास्त्रेण सम्यक्तया स्पष्टतया च बोध्यमानं भवति। अस्मादेव कारणादिदं समेषां मानवानां नितान्त प्रियमस्ति। जनाः यादृशीं प्रीतिम् अस्मिन् शास्त्रे प्रदर्शयन्ति, नैव तथा शास्त्रान्तरे। सम्पूर्णलोकेन शास्त्रमेतत् स्वशुभविधायकत्वेन अवगम्यते। दुःखानां निवारकत्वात् सुखानां विधायकत्वाच्च शास्त्रमेतत् आदरधिया दृश्यते सर्वैरपि जनैः। वस्तुतः अनन्तहितसम्पादकस्य शास्त्रस्यास्य लोकेऽस्मिन् महती उपादेयता अस्ति। मानवः एतादृशः अन्वेषकः प्राणी वर्तते, यत् सः सृष्टिगतानां प्रत्येकं वस्तूनां ज्ञानं प्राप्तुं प्रयतते। वस्तुभिः साकञ्च स्वतादात्म्य संस्थापनाय समीहते। एतत् प्रवृत्तिहेतुत्वात् ज्योतिषशास्त्रेण सहापि सम्बन्धस्थापने तस्य जिज्ञासा प्रबलीभूता। अतः स स्वजीवने विघटमानानां सम्भावितघटनानां स्थितीनां प्रत्यक्षज्ञानार्थं ज्योतिषतत्त्वानाम् अध्ययने प्रवृत्तो अभवत्।
व्यावहारिक ज्ञानेन प्राप्यमानानाम् अनुभवानां ज्योतिषदृष्ट्या किं महत्त्वमस्ति इति ज्ञातुमपि औत्सुक्यं सञ्जातं तस्मिन्। सम्पूर्ण भारतीय ज्ञानस्य आधारो दर्शनशास्त्रमस्ति। हेतुनानेन देशेऽस्मिन् किमपि ज्ञानं दार्शनिकरीत्या परीक्ष्यमाणं भवति, ज्योतिषशास्त्रमपि एतदाधारेणैव अधिगम्यते। ज्योतिषशास्त्रं नाम किमपि अर्वाचीनतया प्रादुर्भूतं शास्त्रमिति अस्य प्राचीनत्वम् अनेनैव सिद्धीकर्तुं शक्यते यदस्य शास्त्रस्य बीजानि वेदेषु तु दृश्यन्ते एव, तत् प्राक्कालेऽपि यत्र तत्र अस्य मूलानि सम्प्राप्यन्ते। प्रसङ्गेऽस्मिन् ज्योतिषशास्त्रस्योत्पत्तिविषयकाः सिद्धान्ताः अत्र निरूप्यमाणाः भवन्ति। आकाशं प्रति दृष्टिसंस्थापने सति मानवमस्तिष्के जिज्ञासा स्मुद्भवति, यदिमानि ग्रहनक्षत्राणि कानि सन्ति, पुच्छलतारकाः के सन्ति, सूर्यः प्रतिदिनं पूर्वदिशि एव कथम् उदेति, ऋतवः क्रमेण कथम् आगच्छन्ति इत्यादयः बहवः प्रश्नाः सम्मुखम् आयान्ति। मानवः स्वभावतैव इदं जिज्ञासते यत् कथम् एतत् सर्वं संविधीयमानमस्ति। मनोवैज्ञानिकदृष्ट्या एतत् ज्ञातुं शक्यते यन्मानवस्य उपर्युक्तया जिज्ञासया एव ज्योतिषशास्त्रस्य रहस्योद्घाटनं जातमस्ति। आदिकाले मानवः अक्षिभ्यामेव ग्रहनक्षत्रतारके इत्यादीनां पर्यवेक्षणं कृतवान्, नैकेषां रहस्यानाम् अवज्ञानं च करोत्। ज्योतिषस्य व्युत्पत्त्यर्थाः। ज्योतिषां सूर्यादिग्रहाणां बोधकं शास्त्रं ज्योतिषमिति, अर्थात् सूर्यादिग्रहाणां कालस्य च बोधकं शास्त्रं ज्योतिषशास्त्रम् उच्यते। ज्योतिषशास्त्रे मुख्यतया ग्रह नक्षत्र धूमकेतु इत्यादीनां ज्योतिःपदार्थानां स्वरूपं, संचारः, परिभ्रमणकालः, ग्रहणं चेत्यादि घटनानां निरूपणं, ग्रह नक्षत्राणां गति स्थिति संचारानुसारं शुभाशुभफलकथनं च क्रियते। केषाञ्चनाभिमतौ ग्रह नक्षत्राणां नभोमण्डले स्थितिः वशात् शास्त्रमिदं विख्यातम्। केषाञ्चनाभिमतौ नभोमण्डले स्थितानि ज्योतिंषि अधिकृत्य या विद्या संचाल्यते सा ज्योतिर्विद्या उच्यते। यस्मिन् शास्त्रे ज्योतिर्विद्यायाः साङ्गोपाङ्गं वर्णनं क्रियते तत् ज्योतिषशास्त्रम् उच्यते। ज्योतिषशास्त्रं पुरातनतमं शास्त्रमस्ति। अस्य शास्त्रस्य बीजानि वेदेषु दृष्टानि भवन्ति। वेदेषु आगतानां ज्योतिषशास्त्रसम्बन्धिनाम् उल्लेखानां विचारः अत्र विशिष्टतया करिष्यमाणो भविष्यति। वेदेषु सम्पूर्णं ज्ञानं भण्डाररूपेण आसीत्। ज्ञानवैशिष्ट्यदृष्ट्या विभिन्नाङ्गानां विभागः नैव कृतः आसीत्। वैदिककाले ज्योतिषस्य पृथक् विवेचनं न कुत्रचित् प्राप्यते, यतो हि वेदाः अखिल ज्ञानराशयो वर्तन्ते। तेषु विविधाः धार्मिक सिद्धान्ताः विशिष्टरूपेण विवर्णिताः सन्ति। प्रथमत्र विचार्यते यत् जगदुत्पत्तिविषये वेदेषु किं लिखितमस्ति। ऋतं च सत्यं चाभिधात् तप्सोऽध्यजायत्, ततो रात्र्यजायत्, ततः समुद्रो अर्णवः, समुद्रादर्णवादधि संवत्सरो अजायत्, अहोरात्राणि विदद्विश्वस्य मिषतो वशी, सूर्या चन्द्रमसौ धाता यथा पूर्वम् अकल्पयत्, दिवं च पृथ्वी चान्तरिक्षमथो स्वः। ऋग्वेद संहितायाम् एतदुक्तमस्ति। एतदाधारेण विवक्तुं शक्यते जगतः अस्तित्वं क्रमेण समागतम्। एतादृशाः मन्त्राः अन्यवेदेष्वपि वर्तन्ते। तैत्तिरीय ब्राह्मणे तत्रोक्तम्।
आपो वा इदमग्रे सलिलमासीत् तेन प्रजापतिरश्राम्यत् कथमिदं स्यादिति सोऽपश्यत् पुष्करपर्णं तिष्ठत् सोऽमन्यत् अस्ति वैवत् यस्मिन्निदमधितिष्ठति स्वराहो रूपं कृत्वोपन्यमज्जत् स पृथिवीमध आर्क्षत् तस्या उपहत्योदमज्जत् तत्पुष्करपर्णे अप्रथयत् यदप्रथयत् तत्पृथिव्यै पृथिवीत्वम् पूर्वं सर्वत्र जलमासीत् ततश्च पृथ्वी समुद्भूतेति वर्णनं कृतमस्ति। तैत्तिरीयोपनिषदि जगदुत्पत्तिविषये इदं वर्णितम् अस्ति। तस्माद्वा एतस्मादात्मन् आकाशः सम्भूतः आकाशाद्वायुः वायोरग्निः अग्नेरापः अद्भ्यः पृथ्वी पृथिव्या ओषधयः ओषधिभ्योऽन्नम् अन्नात् पुरुषः। अत्र सृष्टिक्रमः स्पष्टतया वर्णितोऽस्ति। यदात्मनः आकाशस्योद्भवनं जातम् आकाशात् वायुः प्रादुर्भूतः वायुतः अग्निः सञ्जातः अग्नेः आपः सञ्जाताः जलेभ्यः पृथिव्याः जननम् अभवत् ओषधितः अन्नानि प्रादुर्भवन् अन्येभ्यः पुरुषोत्पत्तिः जातेति। सम्पूर्णस्यास्य जगतः उत्पत्ति विषये यत्किमपि उच्यते तत्र रोदसी द्यावा पृथिवी चेत्यादिकानां शब्दानां वर्णनम् अवश्यमेव उपलभ्यते। ऋक्संहितायां द्युलोकस्य वर्णनम् इत्थं प्राप्यते। तिस्रो द्यावः सवितुर्वा उपस्थाग्वं एका यमस्य भुवने विरासाट् आणिं नरथ्यम् अमृताधितस्थुः द्यौ पृथिव्योर्मध्यभागः अन्तरिक्षमुच्यते। तत्रैव वायोः मेघस्य विद्युतश्च स्थानमस्ति। पक्षिणः तस्मिन्नेवोत्पतन्ति। नाभ्यासीदन्तरिक्षगं शीर्ष्णो द्यौः समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् कल्पयन्। तत्रैव वर्णितमस्ति यच्चन्द्रमा मनसः उद्भूतः सूर्योत्पत्तिः चक्षुषो जाता श्रोत्राद् वायुः प्राणश्च अजायताम् मुखाद् अग्नेरुत्पत्तिः जातेति यथा चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत् श्रोत्राद् वायुश्च प्राणश्च मुखाद् अग्निरजायत। ऐत्रेय ब्राह्मणे उक्तमस्ति द्यौरन्तरिक्षे प्रतिष्ठितान्तरिक्षं पृथिव्याम् एवमेव संवत्सर अयन ऋतुमास पक्ष अहोरात्र सूर्य चंद्र इत्यादि विषय विस्तरेण वर्णितं दृश्यते। वैदिक संहितासु युगादि कालाव्यविचारः वेदानां संहिता भागे ब्राह्मण भागे च बहुविधाः ज्योतिष विषयाः प्रसंगानुसारं प्रतिपादिताः सन्ति। तत्र हि कालचक्रस्य युगे संवत्सरे अयने ऋतुषु मासेषु च विभागः कृतः अस्ति। तेषां क्रमशो विवेचनम् अग्रे क्रियते यथा युग विचारः। ऋग्वेदे कालमानस्य द्योतकः युग शब्दः अनेकत्र प्रयुक्तो अस्ति, किन्तु कल्प शब्दस्य प्रयोगः अस्मिन् अर्थे कुत्रचिदपि न प्राप्यते। ऋक् संहितायां युगस्य विषये उक्तमस्ति तदूचुषे मानुषेमा युगानि कीर्तेन्य मघवानां बिभ्रत उपप्रयन्दस्युः हत्याय वज्रे युद्ध सुनुः श्रवसे नाम दधे। मंत्रस्यास्य व्याख्यां कुर्वन् सायणाचार्यो वदति मनुष्याणां संबन्धिनि इमानि दृश्यमानानि युगानि अहोरात्र संघ निष्पाद्यानि कृतत्रेतादीनि सूर्यात्मना निष्पादयति इति शेषः। सतत्रेतादि युगानि शब्देन गृहीतानि सन्ति, अतो अत्र स्पष्टीकर्तुं शक्यते
यत् वेदानां निर्माणकाले शतादियुगानां प्रचारः प्रसारश्चासीत्, अधोलिखितेन मन्त्रेणापि युगविषयकः प्रयोगः ज्ञातुं शक्यते। दीर्घतमामामतयो जुजुर्वान् दस्मे युगे, अपामर्थं यतीनां ब्रह्मा भवति सारथिः। अत्रोक्तमस्ति यन् ममता पुत्रो दीर्घतम नामा महर्षि अश्विन प्रभावेण स्त्री पुत्रादि कुटुंबिभिः साकं सुखपूर्वकं 10 युग पर्यन्तं जीवेत्। अत्र 10मे युगे इति शब्दः विचारणीयः। मन्त्रस्यास्य व्याख्यां कुर्वन् सायणाचार्यः कथयति 10 युग पर्यन्तं जीवनम् उक्तरूपेण पुरुषार्थ साधको अभवत्, अथवा जीवनम् उत्तर रूपेण पुरुषार्थ साधको अभवत्। व्याख्यया अनया युग प्रमाणस्य ज्ञानं सूत्रां भवति। व्याख्यामेतां दृष्ट्वा मन्त्रस्यार्थो भवति इत्थम्। दीर्घतम नामा ऋषिः अश्विन प्रभावात् सुखपूर्वकं 10 युग पर्यन्तम् अर्थात् 50 वर्ष पर्यन्तं जीवनं यापयेत्। वैदिक काले युगस्य मानं 5 वर्षाण्यपि गृहीतमस्ति कुत्रचित्। ऋक् संहितायां मंत्रान्तरेषु युग शब्दस्य अर्थः कालार्थे अहोरात्रार्थे चापि कृतो अस्ति। यथा पर्जन्यानाहुषा युगा मनः रजांसि दीयथः मन्त्रेऽस्मिन् आगतस्य युग शब्दस्य व्याख्या इत्थं कृता अस्ति। युगोपलक्षितान् कालान् प्रसरादि सावनान् अहोरात्रादि कालान् वा। अनेनात्र स्पष्टि भवति यद् युग शब्दस्य अन्यार्थः अहोरात्र विशिष्टः कालखण्डो क्रियते स्म। अन्यत्र युगे युगे विदध्यम् ऋग्वेद संहितायाम्। अत्र युगे युगे इति शब्दः काले काले इत्यर्थे प्रयुक्तो अस्ति। वाजस्नेयी संहितायां युग विषयकं वर्णनम् इत्थं प्राप्यते। दैव्यं मानुषा युगा। वाजस्नेयी संहितायां मन्त्रेणानेन सिद्धिर्भवति यद् देवयुगं मानुषयुगं चेति भिन्नतया प्रचलितमासीत्। उपर्युक्ता युग प्रक्रिया आलोचनात्मक दृष्ट्या विचार्यते तदा ज्ञायते यद् वैदिक काले युग शब्दः विविधेषु अर्थेषु प्रयुक्तो अस्ति। यत्र कालगणना अभिप्रेता आसीत् तत्र 5 वर्षात्मकस्य युगस्य ग्रहणं भवति स्म। 5 वर्षात्मक युगस्य संवत्सर, परिवत्सर, इदावत्सर, अनुवत्सर, इदवत्सरेति पृथङ् नामानि वर्षाणि गृह्यन्ते स्म। वाजस्नेयी संहितायां तैत्तिरीय ब्राह्मणे च आगतानां मन्त्राणाम् अध्ययनेन निष्कर्षोऽयमुद्भवति यद् वर्षेष्वेतेषु विशिष्टानि कृत्यानि निर्धारितानि आसन्। वर्षस्वामिनः सन्तुष्ट्यै विशिष्टाः यज्ञाः सम्पाद्यन्ते स्म। वैदिक काले कालगणना सम्बद्धाः नैकविधाः कालविभागाः प्रचलिताः आसन्। अन्वेषणेन ज्ञायते यत् सप्ताहस्य प्रचारः कालेऽस्मिन्नासीत्। तत्तत् स्थानेषु युगविषये चर्चा प्राप्यते। देवानां पूर्वे युगे असतः सज्जायत ऋग्वेद संहितायां। तदूचुषे मानुषे मा युगानि ऋग्वेद संहितायां। विश्वे ये मानुषा युगा पान्ति मर्त्यं वृषः तत्रैव। मन्त्रेषु प्रयुक्तो युग शब्दः कालविशेषवाचको अस्ति। देवयुग मानुषयुगयोरन्तरमपि तत्र विनिर्दिष्टम्। ऋग्वेदे संवत्सरादयः युगावयवत्वेन प्रयुक्ताः सन्ति तस्य बीजं यथा निर्दिष्टमस्ति। संवत्सरस्य तदः परिष्ठ यन्मण्डूकाः प्रावृणीशं बभूव ब्राह्मणासः सोमिनो वाचमक्रत् ब्रह्म कृण्वन्तः परिवत्सरीणम्। सायणाचार्यस्य कथनमस्ति यदुक्त ऋचासु प्रयुक्त युग शब्दः कृतत्रेतादिवाचको अस्ति।
एतन् निश्चितम् अस्ति यदेतेषु वाक्येषु प्रयुक्तो युग शब्दः कस्यचिन् कालस्य वाचको अस्ति इति विनिश्चितं नास्ति। ऋक् संहितायां वर्षमेकं 12 चान्द्रमासेषु विभक्तमस्ति। प्रत्येकं तृतीये वर्षे चान्द्रसौरवर्ष समन्वयेन एको मासः अधिको मासः भवति। स एव अधिकमासरूपेण व्यवह्रियते। ऋचासु चमत्कृत्या वर्णनं प्राप्यते वर्षस्य यथा 12 प्रधयश्चक्रमेकं त्रीणि नभ्यानिक ऊतच्चिकेत तस्मिन् साकं त्रिशता न शङ्कवोऽर्पितः षष्ठिर्न चलाचलासः। संवत्सररूपः एकः चक्रो अस्ति, तस्य 12 प्रधयः सन्ति, तस्य च षष्ठ्युत्तरशतत्रयसङ्ख्याकाः शङ्कवः सन्ति। तत्र वर्षविवेचनम्। ऋग्वेदे वर्षस्य वाचकत्वेन शरद हेमन्त इत्यादयाः शब्दाः प्रयुक्ताः सन्ति। शब्दा एते ऋत्वर्थे नैव प्रयुक्ताः सन्ति। तत्रैतेषां प्रयोगः संवत्सरस्यार्थे कृतो अस्ति। गोपथ ब्राह्मणे वर्षस्य कृते हायन शब्दः प्रयुक्तो अस्ति। वाजस्नेयी संहितायां वर्षस्य कृते समा इति शब्दः प्रयुक्तो अस्ति। तेषाग्वं श्रीर्मयि कल्प्यतामस्मिन् लोके शतग्वं समाः कुर्वन्नेवेह कर्माणि जिजीविषेच्छतग्वं समाः। ऋग्वेदे समा इति शब्देन वर्ष शब्दस्यैव प्रतिपादनं कृतमस्ति। समानां मास आकृतिः ऋक् संहितायां प्रोक्तमस्ति। वर्षस्य दिनसंख्या 54,300 इति 65,300 इति वा उक्ता अस्ति। शतपथ ब्राह्मणे अधुनातने अर्थे वर्ष शब्दस्य व्यवहारः क्रियते। वैदिक काले सायन वर्षस्य ग्रहणं कृतमस्ति। आदिकाले निर्यण वर्षस्यापि विचारः क्रियते स्म। वर्षस्य व्युत्पत्तिः शतपथ ब्राह्मणे कृता अस्ति। ऋतुभिर्हि संवत्सरः शक्नोति स्थातुं शतपथ ब्राह्मणे अयन विवेचनम्। अयते यात्यनेन ऋतुत्रयेण सूर्यो दक्षिणासाम् उत्तरासां चेति ऋतुत्रयम् अयनम्। वैदिक साहित्ये अयन विषये शास्त्रीय विवेचनं कृतमस्ति। ऋक् संहितायां नैकेषु स्थानेषु अयन शब्दः प्रयुक्तो अस्ति, किन्तु स्पष्टतया अत्र नैव वक्तुं शक्यते यदयन शब्दः सूर्यस्य दक्षिणायनोत्तरायणयोः द्योतको अस्ति न वेति। शतपथ ब्राह्मणे अधोलिखिता ऋचा उक्ता अस्ति। वसंतो ग्रीष्मो वर्षः ते देवा ऋतवः शरद हेमन्तः शिशिरस्ते पितरो स सूर्यः यत्रोद्गा वर्तते देवेषु तर्हि भवति यत्र दक्षिणा वर्तते पितृषु तर्हि भवति। ऋतूनां वर्णनम्। ऋतुशब्दः ऋ गतौ इत्यस्मात् धातोः निष्पन्नाः। इयत्ति गच्छति अशोक पुष्प विकासादि असाधारण लिंगमिति वसंतादिकाल विशेष ऋतु सच षड्विधः। उदय काले ऋतु विचारः क्रियते स्म। ऋग्वेद संहितायां शरद हेमंत इत्यादीनां ऋतूनां वर्णनम् अनेकत्र प्राप्यते। तैत्तिरीय संहितायाम् उक्तमस्ति मधुश्च माधवश्च वासन्तिकावृतु शुचिश्च ग्रीष्मावृतु नभश्च नभस्यश्च वार्षिकावृतु ईशश्चोर्जश्च शारदावृतु सहश्च सहस्यश्च हैमन्तिकावृतु तपश्च तपस्यश्च शैशिरावृतु। ऋक् संहितायां विविध स्थलेषु ऋतु शब्दाः वर्षस्यार्थे प्रयुक्तो अस्ति। ऐतरेय ब्राह्मणे पंच ऋतवो वर्णिताः सन्ति। तत्र हेमंत शिशिरेति द्वे ऋतु एकस्मिन्नेव रूपे प्रयुक्ते स्तः। 12 मासा पंच ऋतवो हेमंत शिशिरयोः समासेन।
तैत्तिरीय ब्राह्मणे ऋतूनामुल्लेखः इत्थं प्राप्यते। तस्य ते वसन्ताः शिराः, ग्रीष्मो दक्षिणः पक्षः, वर्षः पुच्छं, शरदुत्तरः पक्षः, हेमन्तो मध्यमम्। वर्षस्य शिरः वसन्त ऋतुरस्ति, दक्षिणपक्षः ग्रीष्म ऋतुः वर्तते, वामपक्षः शरद ऋतुः वर्तते, मध्यमभागो वसन्त ऋतुः अस्ति। अत्र वर्षं पक्षिरूपेण अभिमतो अस्ति। ऋतवस्तस्य विविधांगानि सन्ति। तैत्तिरीयसंहितायां ऋतोः पात्ररूपे वर्णनं प्राप्यते। यथा उभयतो मुखं ऋतुपात्रं भवति, को हि तद्वेदः यदृतूनां मुखं। तैत्तिरीयसंहितायां शतपथ ब्राह्मणे अधोलिखिता आख्यायिका विवर्णिता अस्ति, यया ऋतुसम्बद्धं विशिष्टवर्णनं प्राप्तुं शक्यते। प्रजापतिर्ह वै प्रजाः ससृजनास्य पर्वाणि विसस्रं सुः स वै संवत्सर एव प्रजापतिस्तस्यैतानि पर्वाण्यहोरात्रयोः सन्धि पौर्णमासी चामावास्या चतुर्मुखानि। मासानां निरूपणम्। मस्येते परिमीयते यावता कालेन चंद्रवृद्धि क्षयौ स चांद्रो मासः, यद्वा चंद्रवृद्धि क्षयाभ्यां स्वयं मस्यतेति मासः। तथा च सिद्धांत शिरोमणि ग्रंथे मध्यमाधिकारे कालमान व्याख्या प्रसंगे वासना भाष्ये उक्तमस्ति, मस्यन्ते परिमीयन्ते स्वकला वृद्धि हानितः मास एते स्मृताः मासास्त्रिंशत् तिथि समन्विताः। सूर्यस्य राशि गतिर्यत्र परिमीयते स सौरः, अहोरात्राणां 30 संख्या परिमीयते यत्र स सावनः, तदुक्तं ब्रह्म सिद्धान्ते। चान्द्रः शुक्लादिदर्शान्तः सावनस्त्रिंशतादिनैः एकराशौ रविर्यावत् कालं मासः स भास्करः। नाक्षत्रमपि मासं केचिदिच्छन्ति, सर्वरक्ष परिवृत्तैस्तु नाक्षत्रं मास उच्यते। इदानीं ग्रहकक्षा विवेचनम्। वैदिक काले ज्योतिषस्य मौलिक सिद्धान्ताः अपि ज्ञानपथमागताः। ग्रहकक्षायाः स्पष्टतया उल्लेखस्तु वैदिक साहित्ये नैवोपलभ्यते, किन्तु तैत्तिरीय ब्राह्मणस्य कैश्चित् मंत्रैः इदं सिद्धि भवति यत् पृथिवी अंतरिक्षं द्यौः सूर्यः चन्द्रश्चैति क्रमेण ऊर्ध्वगाः सन्ति। तैत्तिरीय संहितायाम् अधोलिखितो मंत्रः वर्तते, यथाग्निः पृथिव्या समनम देवं मह्यं भद्रा सन्नतयः सन्नमन्तु वायवे समनं दन्तरिक्षाय समनमद् यथा वायुरन्तरिक्षेण सूर्याय समनमद् दिवा समनवद् सूर्यो दिवा चन्द्रमसे समनमद् नक्षत्रेभ्यः समनमद् यथा चन्द्रमा नक्षत्रैर्वरुणाय समनमत्। तैत्तिरीय संहितायाम् अर्थात सूर्यः आकाशस्य, चन्द्रमा नक्षत्रमण्डलस्य, वायुश्चान्तरिक्षस्य परिक्रमणं कुर्वन्ति। अग्निदेवः पृथिव्यां निवसति। अभिमतमस्ति अत्र यत् सूर्यादिग्रहाः ऊर्ध्वकक्षासु सञ्चरन्ति। वैदिक संहितासु नक्षत्र विचारः। वैदिक काले ऋषयः नक्षत्र ज्ञानेन परिचिताः आसन्। भारतीय ऋषिभिः पर्यवेक्षण द्वारा एतत् ज्ञातमासीत् यत् सम्पात बिन्दुः भरण्याः चतुर्थ चरणम् अस्ति, अतः कृत्तिकातो नक्षत्र गणना क्रियते स्म। केषाञ्चन विदुषाम् अभिमतमस्ति यत् वैदिक काले कृत्तिका नक्षत्रस्य प्रथम चरणमेव सम्पात बिन्दुरासीत्। अतएव तत्कालीना ज्योतिर्विदा कृत्तिकातो नक्षत्र गणनां कुर्वन्ति स्म। नैकेषु मंत्रेषु नक्षत्राणां नामानि प्राप्यन्ते, यथा वाजिनीवती सूर्यस्य योषा चित्रा मघाराय ईशे वसूनाम्। ऋग्वेद संहितायाम्
यजुर्वेदस्य एकस्मिन् मन्त्रे 27 नक्षत्राणि गन्धर्वनाम्ना विहितानि सन्ति। अनेन ज्ञायते यत् तदानीं 27 नक्षत्राणां प्रचारः आसीत्। किन्तु एतन्नैवाधिगन्तुं शक्यते यन्नक्षत्राणां गणना कथं क्रियते स्म। तैत्तिरीयसंहितायां नक्षत्रसम्बन्धिनो बहवः विषयाः विवर्णिताः सन्ति। केषुचिन् मन्त्रेषु समेषां नक्षत्राणां नामानि प्राप्यन्ते, केषुचिच्च नक्षत्रदेवताः वर्णिताः सन्ति। तैत्तिरीयसंहितायाम् अधोलिखिते अनुवाके सर्वाणि नक्षत्राणि प्राप्यन्ते। कृत्तिका नक्षत्रमग्निर्देवताग्रे रुचस्थ प्रजापतिर्धातुः सोमस्यर्चे त्वा रुचे त्वा भासे त्वा ज्योतिषे त्वा रोहिणी नक्षत्रं प्रजापतिर्देवता मृगशीर्ष नक्षत्रग्वं सोमो देवता आर्द्रा नक्षत्रग्वं रुद्रो देवता पुनर्वसु नक्षत्रं अदितिर्देवता तिस्यो नक्षत्रं बृहस्पतिर्देवता श्रेषा नक्षत्रं सर्पा देवता मघा नक्षत्रं पित्रो देवता फाल्गुनी नक्षत्रं मर्यमा देवता फल्गुनी नक्षत्रं भगो देवता हस्तो नक्षत्रं सविता देवता चित्रा नक्षत्रमिन्द्रो देवता स्वाति नक्षत्रं वायुर्देवता विशाखे नक्षत्रमिन्द्राग्नि देवता अनुराधा नक्षत्रं मित्रे देवता रोहिणी नक्षत्रमिन्द्रो देवता विच्रितौ नक्षत्रं पित्रो देवता देवता साढ़ा नक्षत्रमापो देवता साढ़ा नक्षत्रं विश्वे देवता देवता श्रोणा नक्षत्रं विष्णुर्देवता श्रविष्ठा नक्षत्रं वस्वो देवता शतभिषं नक्षत्रमिन्द्रो देवता प्रोष्ठपदा नक्षत्रम् अजेकपदापाद्देवता प्रोष्ठपदा नक्षत्रं महिर्बुधन्यो देवता रेवती नक्षत्रं पूषा देवता अश्वयुजौ नक्षत्रमश्विनौ देवता भरणी नक्षत्रं यमो देवता पूर्णा पश्चाद्यते देवा अदधुः। वैदिक संहितासु ग्रहाणां विवेचनम्। नवग्रहेषु सूर्यचन्द्रमसोः विवरणं वेदेषु विविधस्थानेषु प्राप्यते, किन्तु एतौ अपि ग्रहरूपेण न कुत्रचित् संसूचितौ स्तः। अनेकेषु स्थानेषु देवतारूपेण एतेषां प्रार्थना कृता अस्ति। अधोलिखिते मन्त्रे ग्रहाणां विषये पर्याप्तं ज्ञानं प्राप्यते। यथा अमीय पंचोक्षणो मध्ये तस्थुर्महो दिवः देवत्रानुप्रवाच्यं सध्रीचीनानीवावृतुर्वित्तं यस्य रोदसी। अस्मिन् मन्त्रे देवशब्दः प्रकटरूपेण नैव आगतोऽस्ति, किन्तु पूर्वापरसन्दर्भेण तस्य अध्याहारः क्रियते। अनेनैव भौमादिपञ्चग्रहाणां स्थितिर्ज्ञायते। वस्तुतः पञ्चदेवाः कुत्रचित् देवरूपेण नैव प्रयुक्ताः सन्ति, किन्तु ऋग्वेदस्य दशममण्डलस्य पञ्चपञ्चाशत्तमे सूक्तेऽपि पञ्चदेव इति शब्दः समागतोऽस्ति। पञ्चदेव शब्दस्य अर्थः पञ्चग्रह इत्येव ग्रहीतुं शक्यते। वैदिककाले गुरुशुक्रौ ग्रहरूपेण अभिमन्येते स्म। एतदाधारेण अधोलिखितो मन्त्रः द्रष्टव्यः। इमान्यद्वपुषे वपुश्चक्रं रथस्य ये मथुः पर्जन्या नाहुषायुगा महना रजांसि दीयथः। ऋग संहितायां वैदिक संहितासु राशि विचारः। यद्यपि ऋग्वेदे राशि विचारः स्पष्टतया नैव प्राप्यते, किन्तु प्रयुक्त मंत्राणां माध्यमेन राशीनां कल्पना क्रियते। द्वादशारं नहि तज्जराय वरवर्ति चक्रं परिद्यामृतस्य आपुत्र अग्ने मिथुनासो अत्र सप्तशतानि विंशतिश्च तस्थुः। मन्त्रेऽस्मिन् द्वादशारिति शब्देन द्वादश राशीनां ग्रहणं क्रियते। ऋक् संहितायां
यत्र चक्रशब्दः प्रयुक्तो अस्ति स राशिचक्रस्यैव बोधकः इति प्रतीयते। द्वादश प्रधयश्चक्रमेकं त्रीणि नभ्यानि क उ तच्चिकेत ऋक् संहितायाम् एतदपि उक्तमस्ति। स्पष्टागम प्रमाणाभावेऽपि युक्तिद्वारा एतद् ज्ञातुं शक्यते यदा आकाशमण्डले नक्षत्राणि सूक्ष्मावयवत्वेन गृह्यन्ते राशयश्च स्थूलावयवत्वेन गृह्यन्ते। यदि सूक्ष्मावयवानां विश्लेषणम् इत्थं प्राप्यते यथा अस्माभिः नक्षत्रविवेचने पूर्वं प्रकटीकृतं तदा स्थूलावयवानां राश्यादीनां वा विचारः अवश्यमेव कृतः स्यात्। कश्चनापि पक्षपातरहितः ज्योतिर्विद् एतदुक्तं न शक्नोति यत् भारतीयाः प्राचीनकाले राशिज्ञानेन अपरिचिताः आसन्। आदिकालीने वेदाङ्गज्योतिषे ज्योतिष्करण्डके च लग्नस्य सुस्पष्टं वर्णनं प्राप्यते। वैदिकसंहितासु ग्रहणविवेचनम् ऋग्वेद संहितायाः पञ्चममण्डलस्य 44तमे सूत्रे सूर्यग्रहणचन्द्रग्रहणयोः विशिष्टं वर्णनं प्राप्यते। तत्रैव ग्रहणकृतोपद्रवशान्त्यै इन्द्रादिदेवानां स्तुतिः कृता अस्ति। ग्रहणस्य कारणं राहुकेतु एवाभिमतौ स्तः ऋक्संहितायां ग्रहणविषयवर्णनं प्राप्यते। यत्त्वा सूर्यस्वरभानुस्तमसा विद्यदासुरः अक्षेत्र विद्यथा मुग्धो भुवनान्यदीधयुः स्वर्भानोरधस् यदिन्द्र माया अवो दिवो वर्तमाना अवाहनं गूलहं सूर्यं तमसा पव्रतेन तुर्येण ब्रह्मणारविन्ददत्रीः मामिमं तव सन्तमत्र इरस्य दुग्धोऽभियसा निगारी त्वं मित्रोऽसि सत्यराधास्तौ मेहावतं वरुणश्च राजा ग्रावणो ब्रह्मा युजुजानः सपर्यन् कीरिणा देवान्नमसो पशिक्षन् अत्रिः सूर्यस्य दिवि चक्षुराधात् स्वर्भानोरपमाया अघुक्षत् यं वै सूर्यं स्वर्भानुस्तमसा विन्ध्यदासुरः अत्रयस्तमन्वविन्दन् न हि अन्ये अशक्नुवन्। ऋग्वेद संहितायां मंत्रे श्वेतेषु सूर्यग्रहण विषयक विवेचनं दृष्टान्तमाध्यमेन प्राप्यते। केतोः ध्वजदण्डः सूर्यध्वजदण्डात् उच्चतरो भवति। भ्रमणवशात् केतुरयं सूर्यग्रहणस्य कारणं भवति। अत्रैतद् ज्ञातुं शक्यते यत् सूर्यग्रहणचन्द्रग्रहणयोः मीमांसा वैदिककाले एव प्रारब्धा आसीत्। कालान्तरे च तस्याः मीमांसायाः विकासः अभवत्। इत्थं हि वेदानां संहिताभागे ब्राह्मणभागे च ज्योतिषविषयकानां विविधानां तत्त्वानां विवेचनं विस्तरेण कृतमस्ति। वेदेषु कालचक्रस्य कल्प युग वर्ष अयन ऋतुमास पक्षादीनां यो हि विभागः कृता तस्य वर्णनमपि तत्र सम्यक् रूपेण दृश्यते। वेदेषु सूर्यः सौरपरिवारग्रहः पृथ्वी अंतरिक्षं द्यौश्च विस्तरेण वर्णिताः सन्ति। सूर्यो हि चन्द्रम् अवलम्ब्य प्रवर्तमानो भवति। नक्षत्राणां ग्रहाणां च शुभम् अशुभं वा फलं भवति। शुभे मुहूर्ते कालचक्रग्रहण खगोलादि विषयाः वेदेषु यथावसरं सूत्ररूपेण सम्पादिताः सन्ति। वैदिक संहितासु ज्योतिष विषयकं प्रमाणम् आधारीकृत्य शास्त्रमेतत् समुद्भूतं पृथ्वीतले। अनेनात्र वक्तुं शक्यते यत् ज्योतिषशास्त्रस्योद्भवः वैदिककाले एव जातः। अनेनात्र वक्तुं शक्यते यत् ज्योतिषशास्त्रस्योद्भवः वैदिककाले एव जातः। अन्य स्पष्ट रूपतायाः प्राप्तौ शनैः शनैः ज्योतिर्विद्भिः
ग्रन्थरचनामाध्यमेन विविधाः प्रयासाः कृताः। इतो अग्रे अस्मिन् विषये अग्रिमे पाठ्यांशे वयं पठिष्यामः। तावत्पर्यन्तं नमस्कारः, धन्यवादः।